ऐक्यं कृत्वा पाद्योः पाद्यासमनार्घ्याणि दत्त्वा स्नानादुपचाराणि विधाय हस्तगन्धपुष्पाक्षणैरभ्यश्च पुष्पैः नमोज्य ॐ शुभकाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विराजाय नमः ॐ विनायकाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ कालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ धूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ दन्तवर्गजाय नमः अभीष्टबलमङ्गलमहागणपतये नमः नानाविधानि परिमापन्न पुष्पाणि समर्पयामि महागणपतये नमः आगरणं धूपमायत्तं जगं चिन्नमनोगरम् आज्ञेयगर्भदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाक्रापयामि बुद्धविश्वाः अत्र कवचाभ्यां द्वाः नारिकेलखण्डस्य कदलीफलानि ताम्बूलानि अरण्यानि निवेदयामि नैवेद्यानन्तरमादमनीयं समर्पयामि